नमस्कार मित्राणि, शुभसन्ध्या। ये खलु टी परीक्षा, पी परीक्षा अथवा CST, OSSTT, CTET निमित्तं सिद्धतां कुर्वन्ति। तत्र कश्चन महत्त्वपूर्णभागं भवत्येव संस्कृतसाहित्यसम्बन्धीयप्रश्नाः एव। अद्य वयं पुनः द्वितीयभागे केचन संस्कृतसाहित्यस्य महत्त्वपूर्णप्रश्नानां विषये आलोचनां कुर्मः। पूर्वमपि प्रथमभागे वयं विंशतिप्रश्नानामपि चर्चां कृतवन्तः। अत्र पुनः वयम् एव विंशतिप्रश्नान् एव आलोचनां कुर्मः एव। विगतेषु दिनेषु वयं संस्कृत पेडागोजि सम्पर्के एव आलोचनां कृतवन्तः। अद्य संस्कृतसाहित्यसम्पर्के आलोचनां कुर्मः एव। पश्यन्तु, यदि भवन्तः अत्र नूतनाः सन्ति तर्हि एव चेनल् सब्स्क्रैब् कुर्वन्तु। संस्कृतनियुक्तिसम्पर्कीयसूचनाः प्राप्तुं भवन्तः इन्स्टाग्राम् द्वारा फलो कर्तुम् अर्हन्ति। PDF इत्यादिकं प्राप्तुं भवन्तः टेलिग्राम् समये प्रविष्टुं शक्नुवन्ति एव। प्रारम्भं कुर्मः। प्रथमप्रश्नः अस्ति, भामिनीविलासस्य प्रणेता कः? अत्यन्तमहत्त्वपूर्णं सत्रं भवति एव। भामिनीविलासस्य प्रणेता कः? चत्वारः विकल्पाः सन्ति: विश्वनाथः, विद्यानाथः, जगन्नाथः, कुमारदासः। समीचीनम् उत्तरं यः जानाति स वक्तुम् अर्हति एव। अत्र भामिनीविलास इत्यस्य रचनाकारः कः अस्ति? विश्वनाथः, विद्यानाथः, जगन्नाथः, कुमारदासः। अत्र पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव जगन्नाथः इति। पंडितराज जगन्नाथ एव भामिनीविलास इत्यस्य एव रचनाकारः भवति। तद्वदेव कदाचित् प्रश्नः अपि भवितुम् अर्हति, विश्वनाथस्य रचितं ग्रन्थं किं? तस्य समीचीनम् उत्तरं साहित्यदर्पणम् इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। द्वितीयप्रश्नः अस्ति, भोजप्रबन्धस्य रचनाकारः कः? भोजप्रबन्ध इति अस्ति, तस्य रचनाकारः कः अस्ति? रुद्रटः, मम्मटः, बल्लालः, विक्रमादित्यः। एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। भोजप्रबन्धस्य रचनाकारः कः अस्ति इति। समीचीनम् उत्तरं यः जानाति वदतु एव तत्र चाट् बाक्स् मध्ये। भोजप्रबन्धस्य रचनाकारः बल्लालः इति भवति। इतोपि किञ्चिदेव चर्चां कुर्मः। एतत्तु ज्ञातवन्तः एव भोजप्रबन्धस्य रचनाकारः बल्लालः भवति इति। किन्तु मम्मटद्वारा रचितं ग्रन्थं किं भवति? काव्यप्रकाशः इति। तद्वदेव अन्यमेकमपि भवति, दण्डिद्वारा विरचितं ग्रन्थं भवति अथवा पुस्तकं भवति काव्यादर्श इति। भोजप्रबन्धस्य रचना भवति अथवा भोजप्रबन्धस्य रचनाकारः भवति बल्लालः इति। मम्मटसम्पर्कीय कदाचित् प्रश्नः भवितुम् अर्हति, मम्मटस्य का कृतिः अस्ति इति। तस्मिन् समये भवन्तः वक्तुं शक्नुवन्ति मम्मटस्य काव्यप्रकाशः इति। परवर्ती समयः अस्ति, परवर्ती प्रश्नं प्रति गच्छामः। छन्दशास्त्रस्य प्रवर्तकः कः? छन्दशास्त्रं जानन्ति, छन्दशास्त्रस्य रचनाकारः कः? छन्दं भवति एव छन्दानुबन्धं भवति एव। यत् पद्यं भवति तत् छन्दानाम् अनुगुणं भवति एव। छन्दे यत्र जतिपात नेतव्या तत्र नेतव्यम्, एवं प्रकारेण गानं करणीयमस्ति। अतः छन्दशास्त्रस्य रचना कः करोति? यदि छन्दशास्त्रं न भवति चेत् सम्यक् रूपेण पद्यानामपि अभ्यासः भवितुमपि न समर्थः भवति। अतः अत्र वदति छन्दशास्त्रस्य प्रवर्तकः कः? कालिदासः, भोपदेवः, पिङ्गलः, गौतमः। समीचीनम् उत्तरं ये जानन्ति वक्तुं शक्नुवन्ति एव। कः भवति एव एतस्य रचनाकारः भवति? छन्दशास्त्रस्य प्रवर्तकः कालिदासः, भूपदेवः, पिङ्गलः, गौतमः। पश्यामः चेत् अत्र समीचीनविकल्पः भवति एव पिङ्गलः इति। पिङ्गलछन्दशास्त्रस्य रचनाकारः भवति। यद्यपि पूर्वमेव मुनयः अस्माकमपि छन्दशास्त्रविषये, ऋषयः अपि लिखितवन्तः छन्दशास्त्राणां विषये, तथापि छन्दशास्त्रस्य सम्पूर्णं यदि इदानीं यत् प्राप्यते तस्य रचनाकारः भवति पिङ्गलः इति। कालिदासः तु भवन्तः जानन्ति एव, कालिदासस्य 7 कृतयः सन्ति एव। यद्यपि तथापि सामान्यरूपेण कालिदासस्य कृतीनां विषये वदामि। महाकाव्यद्वयम्, एकमस्ति कुमारसम्भवं, द्वितीयमस्ति रघुवंशं। रूपकत्रयम् इत्युक्ते नाटकत्रयम्, अभिज्ञानशाकुन्तलं, विक्रमोर्वशीयं, मालविकाग्निमित्रं। तद्वदेव खण्डकाव्यद्वयम्, एकं मेघदूतम्, अपरमस्ति ऋतुसंहारः इति। परवर्ती समयः अस्ति, तद्वदेव गौतमः तु व्याकरणाचार्यः भवति, पुनश्च अस्ति पिङ्गलः तु छन्दशास्त्रस्य प्रवर्तकः, गौतमं तु भवन्तः जानन्ति एव, दार्शनिकः, न्यायदर्शनस्य प्रवर्तकः एव। अक्षपादगौतमनाम्ना अपि प्रसिद्धः भवति एव। केवलं गौतम इति नास्ति, अक्षपादगौतम इति नाम्ना प्रसिद्धः भवति। तस्य कृतिः भवति एव न्यायशास्त्रम् इति। परवर्ती प्रश्नं प्रति गच्छामः। चतुर्थप्रश्नः अस्ति, कौटिल्यस्य ग्रन्थस्य नाम किम्? अथवा कौटिल्यद्वारा विरचितं ग्रन्थं किम् अस्ति? तर्कशास्त्रं, रसशास्त्रं, धर्मशास्त्रम्, अर्थशास्त्रं। सम्प्रति कौटिल्य इत्यस्य अन्यनाम अस्ति एव चाणक्य इति। कुटिलप्रकृति
युक्ते यनः भवति एव कौटिल्यः इति। कौटिल्यस्य ग्रन्थस्य नाम किमस्ति? तर्कशास्त्रं, रसशास्त्रं, धर्मशास्त्रम्, अर्थशास्त्रं, चत्वारः विकल्पाः सन्ति एव। कौटिल्यस्य अपरं नाम कदाचित् प्रश्नः भवितुमर्हति, तस्य समुचित उत्तरं भवति एव चाणक्य इति। अत्र कौटिल्यस्य ग्रन्थस्य नाम किमस्ति? अर्थशास्त्रम् इति कौटिल्यस्य ग्रन्थस्य नाम भवति। कौटिल्यद्वारा विरचितं चाणक्यनीतिदर्पणः भवति अथवा चाणक्यनीतिः इति भवति। तस्य कक्षा अपि सम्प्रति आफ्लैन् द्वारा प्रचलति एव, प्रतिदिनम् एव अत्र ब्रह्मपुरे भवति। वयं प्रयासं कुर्मः अग्रे चाणक्यनीतिः इत्यस्य सम्बन्धे अपि वयं स्वतन्त्रं वीडियो आनयामः, प्रतिदिनम् एकमेकं श्लोकमपि अभ्यासं कुर्मः इति चिन्तनमस्ति। अग्रे तस्यापि योजना भविष्यति एव, यतः वयं नीतिदर्पणविषये अध्ययनं कुर्मः एव। कौटिल्यस्य ग्रन्थस्य नाम किमस्ति? अत्र सम्यक् उत्तरं भवति अर्थशास्त्रमिति। तद्वदेव अग्रे गच्छामः, परवर्तिप्रश्नं प्रति गच्छामः। पञ्चमप्रश्नः अस्ति, एतेषु कथमम् अलङ्कारशास्त्रम्? अत्र चत्वारः विकल्पाः सन्ति, तेषु अलङ्कारशास्त्रं किमिति अस्ति एव। गीतगोविन्दं, लट्टकमेलकं, वृद्धचरितं, शृङ्गारप्रकाशः। विकल्पं दृष्ट्वा भवन्तः उत्तरं वक्तुं शक्नुवन्ति, अत्र संशयः नास्ति। अलङ्कारशास्त्रस्य एतेषु अलङ्कारशास्त्रं किमस्ति? समीचीनम् उत्तरं भवति एव शृङ्गारप्रकाशः इति। विकल्पः एव तादृशः अस्ति एव, शृङ्गार इत्यादीनाम् एव प्रयोगः भवति अस्माकं साहित्यक्षेत्रे, अतः साहित्ये एव अलङ्कार इत्यादीनाम् प्रयोगः भवति, अतः सम्यक् विकल्पः अत्र भवति एव शृङ्गारप्रकाशः इति। अन्ये विकल्पान् पश्यन्तु, यथा गीतगोविन्द इति अस्ति। गीतगोविन्दस्य रचनाकारकः अस्ति भक्तकविजयदेवः, उत्कलीयः एव। परवर्तिसमये अस्ति वृद्धचरितं। वृद्धचरितम् इति कदाचित् प्रश्नः भवितुम् अर्हति, वृद्धचरित इत्यस्य रचनाकारकः अस्ति इति। बुद्धचरितं यद् भवति तस्य रचनाकारः भवति अश्वघोषः इति। प्रश्नः कदाचित् भवति एव। बुद्धचरितमपि अस्माकं महाकाव्यम् एकं भवति। अश्वघोषः यः भवति सः एकं बुद्धस्य अत्यन्तप्रियः आसीत् एव। बौद्धदर्शनविषये बहु अध्ययनं कृतवान्, बौद्धदार्शनिकः अपि आसीत्। परवर्तिसमये बुद्धस्य चरित्रमेव लिखति बुद्धचरितम् इति। परवर्तिसमये परवर्तिप्रश्नं प्रति गच्छामः। साहित्यशास्त्रस्य प्रसिद्धं नामान्तरं किम् अस्ति? वयं तु जानीमः एव साहित्यशास्त्रम् इति वदामः, किन्तु साहित्यशास्त्रस्य अन्यनाम किम् अस्ति इति प्रश्नं करोति अत्र। अलङ्कारशास्त्रं, शब्दशास्त्रं, तर्कशास्त्रं, समाजशास्त्रं। समाजशास्त्रमिति इदानीं प्रसिद्धं भवति चाणक्यस्य अर्थशास्त्रम्। अर्थशास्त्रस्य अपि अपरनाम समाजशास्त्रमिति जनाः वदन्ति। शब्दशास्त्रं भवति व्याकरणशास्त्रं। व्याकरणशास्त्रस्य अन्यनाम भवति एव शब्दशास्त्रमिति। अतः तृतीय, द्वितीय अथवा चतुर्थविकल्पः तु न भवति एव। साहित्यदर्पणस्य प्रसिद्धनामान्तरं भवति एव अलङ्कारशास्त्रमिति। अलङ्कारयुक्तं भवति यत्, यस्मात् एव तद् भवति अलङ्कारशास्त्रं। यत्र अलङ्कारादीनां प्रयोगः अधिकाधिकः भवति तदेव उच्यते अलङ्कारशास्त्रम् इति। साहित्यं विना अन्य कुत्रापि भवन्तः एतादृशं चिन्तनं प्राप्तुं न अर्हति। अलङ्कारस्य प्रयोगः व्याकरणं न भवति, ज्योतिषे न भवति, दर्शने न भवति, केवलं साहित्यक्षेत्रे एव अलङ्कारादीनामेव प्रयोगः अधिकाधिकः भवति एव। परवर्तिप्रश्नं प्रति गच्छामः। हर्षवर्धनविरचितं नाटिका का? इत्युक्ते हर्षवर्धनस्य कृति एतेषु किम् अस्ति इति प्रश्नं करोति एव। हर्षवर्धन अत्र पश्यन्तु, अवन्तिसुन्दरीकथा, मालविकाग्निमित्रं, रत्नावली, कादम्बरी, एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। समीचीनम् उत्तरं किं भवितुम् अर्हति भवन्तः वक्तुम् अर्हन्ति एव। हर्षवर्धनद्वारा विरचितं कृति एतेषु किं भवति इति प्रश्नं करोति एव। पश्यन्तु, मालविका इति अस्ति। मालविका इत्युक्ते मालविका अग्निमित्रम् इति भवति एव, तस्य पूर्णं भवति मालविका अग्निमित्रम्। एतत् कस्य अस्ति इत्युक्ते कालिदासस्य अस्ति। कालिदासस्य प्रथमं नाटकमस्ति मालविका अग्निमित्रम् इति। तद्वदेव कादम्बरी अस्ति। पश्यन्तु, कादम्बरी भवति बाणभट्टस्य कृति। बाणभट्टस्य कृतित्रयं भवति एव, एकं कादम्बरी, द्वितीयं चण्डीशतकं, तृतीयं भवति हर्षचरितं। श्रीहर्षस्य एव जीवनचरित्रम् अत्र वर्णनं करोति, अतः हर्षचरितम् एवं प्रकारेण कृतित्रयं, कादम्बरी, चण्डीशतकं, हर्षचरितं, बाणभट्टस्य कृतित्रयं भवति। कादम्बरी अपि जनानां मतं भवति, कादम्बरी अपि तस्य पूर्णकृतिः न भवति, कादम्बरीम् अर्धं विलिख्य एव सः दिवं गतः इति। अस्तु, परवर्ती अग्रे वयम् अत्र चर्चामेव कुर्मः। हर्षवर्धनविरचितं नाटक अथवा नाटिका का? अत्र सम्यक् विकल्पः भवति रत्नावली इति। रत्नावली इति नाटिकायाः रचनाकारः भवति हर्षवर्धनः एव। एतत् ज्ञातवन्तः, मालविका अग्निमित्रस्य रचनाकारः कालिदासः, कादम्बरी भवति बाणभट्टः। कदाचित् अवन्तिसुन्दरीकथा इत्यस्य रचनाकारः कः इति अपि प्रश्नः भवितुम् अर्हति एव।
अवन्तिसुन्दरी कथा इत्यस्य रचनाकारः कः इति प्रश्नः कदाचित् भवितुम् अर्हति। अतः सम्यक् भवत्येव दण्डी इति। दण्डी एव अवन्तिसुन्दरी कथा इत्यस्य एव रचनां करोति। दण्डिनः अपि तत्र कृतित्रयं भवति। काव्यादर्शमेकं भवति, पुनश्च भवति दशकुमारचरितम्, अन्यम् अपरमेकं भवति अवन्तिसुन्दरी कथा एव। दण्डिनः अपि कृतित्रयमेव, अवन्तिसुन्दरी कथा, काव्यादर्श, पुनश्च अस्ति एव दशकुमारचरितम् इति। एकं प्रसिद्धं श्लोकमपि तदर्थमपि अस्ति। उपमा कालिदासस्य, एतत् स्मरणे स्थापनीयम्, ओसेस्टि परीक्षा मध्ये आगच्छति एव। उपमा कालिदासस्य भारवे अर्थगौरवं दण्डीनः पदलालित्यम् इत्युक्ते दण्डेः समीपे कीदृशं गुणम् आसीत्, पदस्य महत्त्वं तत्र आसीत्। दण्डीनः पदलालित्यं माघे सन्ति त्रयो गुणाः। एतस्मात् सन्दर्भात् श्लोकात् प्रश्नः कदाचित् भवति एव, अतः स्मरणे एतत् स्थापयन्तु एव। परवर्ती प्रश्नः अस्ति, अनुद्दिश्य मन्दोऽपि न प्रवर्तते। अत्र पूर्वं शून्यस्थानं भवेत् एव। डेस् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। प्रयोजनम्, अधिकारिणं, विषयं, सम्बन्धम् अयमस्ति। सम्यक् उत्तरम् अत्र किं भवति इत्युक्ते प्रयोजनं। प्रयोजनं विना, प्रयोजनम् इत्युक्ते आवश्यकम्, आवश्यकं विना, आवश्यकं न दृष्ट्वा मन्दोऽपि न प्रवर्तते। एकः चोरः अस्ति, तस्य प्रयोजनम् इत्युक्ते आवश्यकं किमपि भवति एव। किम् आवश्यकं भवति नाम तस्य कापि समस्या अस्ति, गृहे समस्या अस्ति, अथवा तस्य समाजे कापि समस्या अस्ति, तस्मात् कारणात् सः चोरिकार्यं करोति। सम्प्रति तु सर्वे चोरिकार्यं कुर्वन्ति, केचन रात्रिकाले चोरिकार्यं कुर्वन्ति, केचन दिवसे एव चोरिकार्यं कुर्वन्ति एव। सर्वेषां सम्मुखे केचन कुर्वन्ति, केचन रात्रिकाले कुर्वन्ति, किन्तु सर्वेषां किमपि तत्र प्रयोजनं भवति। कस्यचित् धनस्य अभावः भवति, कस्यचित् रुग्णकारणात् धनस्य सङ्ग्रहं करोति, भिन्नभिन्नं भवति एव। अतः अत्र वदति प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। परवर्ती प्रश्नं प्रति गच्छामः। साहित्यदर्पणकारमते काव्यप्रयोजनम् अन्यतमः दुःखम्, ईश्वरः, मोक्षः, एतेषु न कोऽपि इति चत्वारः विकल्पाः सन्ति एव। अत्र वदति साहित्यदर्पणकारमते, साहित्यदर्पणकारः कः अस्ति तु भवन्तः जानन्ति एव। साहित्यदर्पणस्य रचनाकारः कः अस्ति इति कदाचित् प्रश्नः भवितुम् अर्हति। साहित्यदर्पणस्य रचनाकारः भवति विश्वनाथकविराजः। विश्वनाथकविराजस्य मतानुसारं काव्यप्रयोजनस्य अन्यतमः, काव्यप्रयोजनं किमर्थमस्ति, काव्यं किमर्थम् एकः जनः पठति, एतत् ज्ञातव्यमेव। किमर्थम् अहं काव्यं पठामि, एतत्तु मम ज्ञातव्यमेव। दुःखप्राप्तिनिमित्तम् अथवा ईश्वरप्राप्तिनिमित्तं, मोक्षप्राप्तिनिमित्तं अथवा किमपि नास्ति एव। पश्यामः चेत् तत्र समीचीनं उत्तरं भवति मोक्षप्राप्तिनिमित्तं। साहित्यदर्पणकारस्य मतं भवति यदि वयं मोक्षं प्राप्तुम् इच्छामः, तदर्थं वयं किं कर्तुं शक्नुमः, साहित्यं पठामः। परवर्ती प्रश्नः अस्ति, दशमप्रश्नः एव अस्ति। सुकोपनिषदः कम् अभिप्रेत्य ग्रन्थकारेण योजितः। सुकोपनिषदं जानाति एव। सुकनासु उपदेशः, क्षम्यतां, सुकोपनिषद् इति मया उक्तम् एव। सुकनासु उपदेशः कम् अभिप्रेत्य, कम् अभिप्रेत्य इत्युक्ते कम् आधारीकृत्य एव ग्रन्थकारेण योजितः इति अत्र प्रश्नं करोति। तारापीडं, चन्द्रपीडं, पुण्डरीकं, वैशापयनं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सुकनासु उपदेशः चन्द्रपीडम् आधारीकृत्य एव एतस्य रचनमेव भवति एव। अतः रचनाकारः चन्द्रपीडं दृष्ट्वा एव एतस्य रचनां करोति एव। अग्रे गच्छामः परवर्ती प्रश्नं। ततः पूर्वं सुकनासु उपदेशः किं भवति, बाणभट्टद्वारा विरचितं कादम्बरी इत्यस्य एव कश्चन भागः भवति एव। यथा महाभारतस्य कश्चन अंशः भवति श्रीमद्भगवद्गीता, तद्वदेव सुकनासु उपदेशः नाम कादम्बरी इति ग्रन्थस्य कश्चन भागः भवति एव। यत्र किं भवति, तारापीड इति राजा, तारापीडः इति राजा भवति। तस्य एव किं भवति, पुनः एकः पुत्रः अस्ति यस्य नाम भवति चन्द्रापीडः इति। तस्मै उपदेशं ददाति सुकनासः। सुकनासः कः अस्ति, सुकनासः भवति तारापीड इत्यस्य एव मन्त्री एव, मुख्यमन्त्री अस्ति। सः एव तत्र चन्द्रपीडम् एव उपदेशं ददाति, अतः तदनुगुणमेव बाणभट्टः अत्र सुकनासु उपदेशः इति स्थापयति एव। अग्रे गच्छामः एव परवर्ती प्रश्नं प्रति। 11 प्रश्नः अस्ति। अश्वघोषस्य वृद्धचरितम् एकं महाकाव्यम्, अत्र संशयः नास्ति एव। तस्य विरचितम् अपरं महाकाव्यं किम्। अश्वघोषः एकं रचना, तस्य कृतिः अस्ति यद् भवति एव वृद्धचरितम् इति। पूर्वमेव अहम् उक्तवान्, वृद्धचरितम् अश्वघोषस्य कृतिः अस्ति। सः एकः बौद्धिकः एव आसीत्, बौद्धधर्मावलम्बी एव आसीत्।
अतः स बुद्धस्य विषये एव बुद्धस्य चरित्रम् आधारीकृत्य एव ग्रन्थं महाकाव्यं लिखति। तद्वदेव अत्र प्रश्नं करोति तस्य अन्यमेकं महाकाव्यं किम् अस्ति इति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति सौन्दरनन्दनम् इति। सौन्दरनन्दनम् इति तस्य अन्य एकमेव कृतिः भवति, महाकाव्यं भवति एव। अत्र पश्यन्तु अन्यविकल्पान् एकवारं। इतोपि महाकाव्यविषयः अस्ति, अतः महाकाव्यानां विषये सामान्यरूपेण चर्चां कुर्मः। कुमारसम्भवं, नैषधीयचरितं, हरविजयं तु महाकाव्ये न आगच्छति एव। कुमारसम्भवं, नैषधीयचरितं, रघुवंशं, शिशुपालवधम्, इमे चत्वारः एव पञ्चमहाकाव्येषु एव अन्तर्गताः सन्ति। अन्यमेकं महाकाव्यं किम् अस्ति भवन्तः तत् कामेण्ट् बाक्स् मध्ये निश्चयेन वदन्तु एव। अग्रे गच्छामः परवर्तिप्रश्नं प्रति। 12 प्रश्नः अस्ति। अधृतरसस्य स्थायीभावो अस्ति क्रोध, उत्साह, रति, विस्मयः। चतुर्विकल्पाः सन्ति एव। अधृतरसस्य स्थायीभावः किम् अस्ति? क्रोधः, उत्साहः, रति, विस्मयः। समीचीनं यदि विकल्पम् अत्र पश्यामः, अत्र समीचीनविकल्पः भवति एव चतुर्थविकल्पः विस्मयः इति। परवर्तिप्रश्नं प्रति गच्छामः। परवर्तिप्रश्नः अस्ति नाट्यशास्त्रस्य अभिनवभारती नाटिकारः कः? नाट्यशास्त्रस्य अभिनव, नाट्यशास्त्र इति शब्दम् आगच्छति चेत् कदाचित् नाट्यशास्त्रस्य रचनाकारः कः इति प्रश्नः भवितुम् अर्हति। तत्र नाट्यकारः भरतमुनिः भवति एव। नाट्यशास्त्रस्य अभिनवभारती नाटिकाकारः कः? कुमारगुप्तः, आनन्दवर्धनः, अभिनवगुप्तः, विष्णुशर्मा। एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। समीचीनम् उत्तरं यत् किं भवति भवन्तः वक्तुं शक्नुवन्ति एव। अत्र नाट्यशास्त्रस्य अभिनवभारती नाटिकाकारः भवति एव अभिनवगुप्तः इति। परवर्ति प्रश्नं प्रति गच्छामः। गाथा सप्तशती केन रचिता? बाणभट्टेन, शातवाहनेन, विक्रमेण, बिल्हणेन। चत्वारः विकल्पाः एवं प्रकारेण भवन्ति। समीचीनम् उत्तरं भवन्तः वक्तुम् अर्हन्ति एव। गाथा सप्तशती केन द्वारा विरचितम् अस्ति? अत्र पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति एव सातवाहनद्वारा विरचितम् एव ग्रन्थं भवति गाथा सप्तशती इति। तद्वदेव अन्ये केचन सन्ति, यथा बाणभट्टस्य तु जानन्ति एव हर्षचरितं, कादम्बरी, चण्डीशतकम्, इमे सर्वे भवन्ति एव नाम बाणभट्टस्य कृतिः एव। कदाचित् प्रश्नः एवमपि आगच्छति शुकनासु उपनिषदः कस्य कृतिः अस्ति इति। तत्र भवन्तः बाणभट्ट इति लेखितुं शक्नुवन्ति, यतोहि बाणभट्टस्य विरचितं कादम्बरीग्रन्थस्य एव एकः अंशः भवति शुकनासु उपनिषदः इति। अतः एतत् स्मरणे किञ्चित् स्थापयन्तु एव। अग्रे पश्यन्तु गाथा सप्तशती केन विरचितं? शातवाहनेन। बाणभट्टस्य कृतीनां विषये ज्ञातवन्तः। अनन्तरम् अस्ति पश्यन्तु बिल्हणद्वारा विरचितं ग्रन्थं भवति चौरपञ्चासिका इति। चौरपञ्चासिका एव एतस्य एव रचनाकारः भवति बिल्हणः इति। परवर्ति प्रश्नं प्रति गच्छामः। प्रतिकूलताम् उपगते हि विधौ विफलत्वम् एति बहुसाधनता इति पद्यं कस्य अलङ्कारस्य उदाहरणम् अस्ति? प्रतिकूलताम् उपगते हि विधौ विफलत्वम् एति बहुसाधनता इति पद्यं कस्य अलङ्कारस्य उदाहरणम् अस्ति? उपमायाः, उत्प्रेक्ष्यायाः, श्लेषस्य, वक्रोक्तेः। अलङ्कारसम्पर्कीयः प्रश्नः अस्ति। समीचीनं उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति एव श्लेष अलङ्कारस्य एव अत्र उदाहरणं भवति एव श्लेषस्य इति। परवर्ति प्रश्नः अस्ति वक्रोक्ति द्विधा प्रसिद्धा, एका श्लेषवक्रोक्ति, अपरा एका का? वक्रोक्ति इति तु भवन्तः अवगच्छन्ति अलङ्कारस्य एव भवति नाम वक्रोक्ति इति द्विधा प्रसिद्धा। एकः भवति एव किं श्लेषवक्रोक्ति, अन्यमेकं किं तस्य अपरा एका नाम किम् अस्ति इति। अत्र पश्यामः चेत् अत्र सम्यक् उत्तरं भवति काकुवकोक्ति इति। काकुवकोक्ति इति तस्य अन्य नाम भवति एव। परवर्ति प्रश्नं प्रति गच्छामः। अत्यन्तसरलः एव प्रश्नः अस्ति। अभिज्ञानशाकुन्तले अलङ्काराणाम् अङ्कानां संख्या किमर्थम्? अलङ्कार इति नास्ति, अङ्कानाम्। अभिज्ञानशाकुन्तले अङ्कानां संख्या का अस्ति? 5, 8, 3, 7। समीचीनम् उत्तरं तु अत्यन्तं भवति एव। तत्र समीचीनम् उत्तरं भवति 7 इति। अत्र संशयः नास्ति, अत्यन्तसरलः प्रश्नः भवति एव। अभिज्ञानशाकुन्तलं विरचितं भवति कालिदासद्वारा। कालिदासेन एव एतस्य रचनां कृतवान् एव। तस्य इतोपि द्वयं रूपकं प्रसिद्धं भवति। एकं भवति मालविक अग्निमित्रम्, अन्यमेकं भवति विक्रमोर्वशीयमेव। प्रथमकृतिः भवति तस्य नाटकं मालविक अग्निमित्रम् इति। नाटकक्षेत्रे प्रसिद्धं नाटकम् अभिज्ञानशाकुन्तलम्। अग्रे गच्छामः। परवर्ति प्रश्नं शकुन्तलायाः दुष्यन्तेन सह पुनर्मेलनम् एकस्य ऋषेः आश्रमे भवति। सः कः ऋषिः? शकुन्तला इत्यस्य मेलनं भवति
पुनर्मेलनं भवति। मेलनम् इत्युक्ते पुनर्मेलनं भवति एकस्य ऋषेः आश्रमे। सः ऋषिः कः भवति? कण्वः, मारीची, जाबाली, गौतम, चत्वारः नामानि सन्ति एव। समीचीनम् उत्तरमेव भवन्तः वक्तुम् अर्हन्ति एव। अत्र सप्तमे अङ्के एव पुनः मेलनं भवति शकुन्तला पुनश्च दुष्यन्त एतयोः। अत्र समीचीनम् उत्तरं भवति भगवता मारीच ऋषि। मारीच ऋषे एव आश्रमे एव शकुन्तला दुष्यन्त एतयोः मेलनं पुनरेकवारं भवति। अतः समीचीनविकल्पः भवति ऋषि मारीचः इति। परवर्ती प्रश्नं प्रति गच्छामः। अलङ्काराणां मिश्रणेन द्वौ अलङ्कारौ भवतः तौ कौ? अलङ्कारयोः यदि मिश्रणं कुर्मः नूतन अलङ्कारम् एकम् आगच्छति। तद् अलङ्कारः किम् अस्ति इति प्रश्नं करोति अत्र। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। उपमारूपके विशेषोक्तिविभावने अन्वयो उपमेयोः संसृष्टिसङ्करी इति। समीचीनम् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति संसृष्टिसङ्करी। एतदेव अत्र अन्तिमविकल्पः एव समीचीनम् उत्तरं भवति एव। परवर्ती तथा अन्तिमं प्रश्नं पश्यन्तु। त्रिवर्गसाधनं नाट्यम् इति कस्य उक्ति? त्रिवर्गसाधनं नाट्यम् इति कस्य उक्ति? अग्निपुराणस्य, विष्णुपुराणस्य, श्रीमद्भागवतस्य, भावप्रकाशस्य। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। त्रिवर्णसाधनं नाट्यम् इति कस्य उक्ति भवति? अग्निपुराणस्य एव अत्र उक्तिः एव एतदस्ति एव। अग्निपुराणसम्पर्कीय एव उक्तिः एतद् भवति एव। मित्राणि एतद् अद्यतनसत्रम् आसीत् यत्र वयं परीक्षासम्पर्कीय केचन महत्त्वपूर्णप्रश्नान् आलोचनां कृतवन्तः। पुनः मिलामः अग्रिमसत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं वन्दे संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्कारः, शुभरात्रिः।